అందరికీ నమస్కారం. మీ మిత్రం ఇప్పుడు భగవద్గీతలో 12వ అధ్యాయం చెప్పబోతున్నాము. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ ద్వాదశోऽధ్యాయः భక్తి యోగः. అర్జున ఉవాచ ఏవం సతతయుక్తాయే మత్తా స్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమాః. శ్రీభగవాన్ ఉవాచ మయ్యావేశమనో ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः. ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियमेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. तेषोऽधिकतरस्तेषां अव्यक्ता सत्तचेतसा अव्यक्ता हि कते दुःखं देहवद्भिरवाप्यते. एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येनैव योगेन माच्चायन्त उपासते तेषामहं समुद्धता विद्युसंसारसागर भवामि न चिरात् पार्थ मय्यावेशितचेतसा. मय्येव नादस्व मयि बुद्धिं निवेशय निवशिष्यति मय्येव अतभूतं न संशयः. अथ चित्तं समादातुं न शक्नोषि न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय. अभ्यासेच समर्थोऽसि मत्कर्म परमो भव. मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अदैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः. सर्वकर्मफलत्यागं ततः कुर्यादात्मवान्. श्रेयो हि ध्यानमभ्यासात् ध्यानात् ध्यानं विशिष्यते. ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च. निर्ममो निरहङ्कारः समदुःखसुखक्षमी. सन्तुष्टस्तदतं यो हि यतात्मा दृढनिश्चयः. मय्यर्पितमनो बुद्धिः भक्तिमान् मे प्रियो नरः. यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् मे यस्य मे प्रियः. समशत्रौ च मित्रे च तदा मानापमानयोः. शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः. तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टस्तेन केनचित्. अनिकेतदसंरमतिः भक्तिमान् मे प्रियो नरः. एतदन्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमा भक्तास्ते जीव मे प्रियाः. ॐ तत्सदिति. श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्तियोग नाम द्वादशोऽध्यायः.